ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणे स्मः। प्रकरणस्यास्य तत्र अवान्तरप्रकरणम् अस्माभिः गते पाठे समापितं। तच्च प्राग्द्वितीयप्रकरणम् अथवा यदधिकारप्रकरणम् अस्माभिः पठितं। तस्य अन्तिमः पाठः चतुर्थः पाठः गतपाठः प्रवृत्तः। तस्मिन् चतुर्थे पाठे सर्वादौ वयं तत्र सूत्रं पठितवन्तः। कथादिभ्यष्ठक् इति। तत्र कथादिगणपठितेभ्यः शब्देभ्यः तत्र साधु इत्यस्मिन् अर्थे यत् प्रत्ययः ठक् इति प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। किञ्च कथायां साधुः इत्यस्मिन् अर्थे तत्र काथिकः इति उदाहरणमपि अस्माभिः साधितं। ततः परं तत्र अग्रिमं सूत्रं पठितं गुडादिभ्यष्ठञ् इति। गुडादिगणे पठितेभ्यः शब्देभ्यः ठञ् इति प्रत्ययः भवति इति तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः। तत्र गुडे साधुः इत्यस्मिन् अर्थे तत्र गौडिकः गुडे एवं गौडिकः इक्षुः इति रूपं साधितम्। एवमेव सक्तुषु साधुः यवः साक्तुकः यवः इत्यपि उदाहरणान्तरं तत्र अस्माभिः दृष्टं। तदनन्तरं पथ्यतिथि वसति स्वपतेर्ढञ् इति सूत्रम् अस्माभिः पाठितं। तत्र साधु इत्यस्मिन्नेव अर्थे सूत्रे पठितेभ्यः शब्देभ्यः तत्र ढञ् इति प्रत्ययः भवति इति तस्य अर्थः अस्माभिः दृष्टः। पथि साधु पाथेयम्, अतिथौ साधु आतिथेयम्, वसतौ साधुः वासतेयी रात्रिः इति उदाहरणानि अस्माभिः दृष्टं। वासतेयी रात्रिः, वासतेयं धनं, नपुंसकलिङ्गे वासतेयम् इत्यपि रूपं तत्र साधितं। तदनन्तरं सभायायः, तत्र साधु इत्यस्मिन् अर्थे एव सभः इत्यस्मात् शब्दात् यः प्रत्ययः पठितः सभ्यः इति रूपं साधितं। तदनन्तरं समानतीर्थे वासी इत्यनेन सूत्रेण समानतीर्थे वासी इत्यस्मिन् अर्थे तत्र समानतीर्थ इति शब्दात् तत्र यत् प्रत्ययः पठितः सतीर्थ्यः इति रूपं तत्र अस्माभिः साधितम्। ततः च अनन्तरम् समानतीर्थे वासी इत्यनेन औत्सर्गिकः यत् प्रत्ययः एव विहितः। तदनन्तरं समानोदरे शयित ओचोदात्तः इति सूत्रं पठितं। तेन समानोदर इत्यस्मात् शब्दात् यत् प्रत्ययः पठितः, यदि समानोदरे एव शयनं नाम गर्भत्वेन स्थितं भवति यदि, तर्हि तादृशविवक्षायां तत्र यत् इति प्रत्ययः भवति। अपि च समानोदर इति शब्दस्य यः ओकारः तस्य उदात्तत्वमपि भवति। समानोदर्यः इति समानोदर्यो भ्राता इति उदाहरणं तत्र साधितं। समाने उदरे शयितः अर्थात् स्थितः यः भ्राता सः भ्राता समानोदर्यः भवति इति तत्र अस्माभिः पठितं। तदनन्तरम् अस्माभिः अन्ते सूत्रं तत्र पठितं सोदराद्यः इति। तेन सूत्रेण य इति प्रत्ययः समानोदर इति शब्दात् क्रियते। समानशब्दस्य स्थाने विभाषोदर इत्यनेन विकल्पेन तत्र स इति आदेशः भवति। अतः सोदर्य इति उदाहरणं तत्र सिद्ध्यति। अर्थस्तु पूर्वदेव भवति इति तत्र उक्तम्। अर्थः प्रागवति इति अयम् अन्तिमः पाठः प्राग्द्वितीयप्रकरणस्य अथवा यदधिकारप्रकरणस्य अस्माभिः पठितः। अधुना अस्माभिः तद्धितप्रकरणस्य अवान्तरप्रकरणान्तरम् अग्रिमं
पठ्यते तच्च एवं ग्रन्थकारः कथयति तत्र अथ तद्धितेषु छयद्विधिप्रकरणम् इति इदं प्रकरणम् अधुना अस्माभिः पठ्यते। समीचीनम्। अस्य प्रकरणस्य छयद्विधिप्रकरणम् इत्यपि वर्तते। छयदधिकारप्रकरणम् अथवा छयदधिकारः इत्यपि वक्तुं शक्यते खलु। छयतोरधिकारः अत्र भवति, अतः छयदधिकारप्रकरणं वा छयदविधिप्रकरणं वा इत्यपि अस्माभिः अत्र वक्तुं शक्यते। कुतः? यतोहि अत्र पठितेभ्यः शब्देभ्यः तत्र प्रत्ययद्वयं विधीयते। छ प्रत्ययः, यत् इति प्रत्ययश्च। मध्ये अपवादाः भवितुम् अर्हन्ति, परन्तु अत्र छ प्रत्ययः वस्तुतः औत्सर्गिकः भवति। तस्य अपवादः यत् अपि अत्र उच्यते। तस्यैव उत्तरोत्तरसूत्रेषु प्रवृत्तिः भवति। उत्तरोत्तरसूत्रे पठितेभ्यः शब्देभ्यः तस्याः प्रवृत्तिः भवति, परन्तु तत्र उभयोः अपि अत्र प्रकरणे समानरूपेण अधिकारः भवति। अतः कृत्वा छयद्विधिप्रकरणम् एतदुच्यते, अथवा छयदधिकारप्रकरणम् इति वा अस्य कृते वयं कथयामः। समीचीनं। तर्हि इति एतत् स्वारस्यम् अस्य प्रकरणस्य नामकरणस्य भवति। अत्र इदानीम् उत्सर्गः पठनीयः वर्तते अस्माभिः। तदर्थम् आदौ तत्र सूत्रम् अस्ति उच्यमानं प्राक्रीताच्छः इति। तत्र प्राक् इति अव्ययं भवति, एवं किल। प्रथमा विभक्तेः नैव अव्ययं भवति। अव्यये तु विभक्तिकल्पना एव न क्रियते। अस्तु, सर्वेषु न क्रियते, क्वचित् क्रियते। नाम सर्वविधेषु अव्ययेषु विभक्तिकल्पनं न क्रियते। यतः कानिचन अव्ययानि तत्र विभक्तिभेदोऽपि भवति, यतः अव्ययीभावनिष्पन्नानि अव्ययानि। अस्तु, ततः तत्र क्रीतात् इति द्वितीयं पदं वर्तते। पञ्चमी विभक्तिः, एकवचनं च तत्र वर्तते क्रीतात् इति पदे। तृतीयं पदं छः इति भवति। तत्र छ तदेव छ इति प्रथमान्तं भवति। प्रकृते नाम प्रकृतसूत्रं प्रति तदेव, नाम अस्माकं तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वा आद्युदात्तश्च, नाम तेषामपि अत्र आगमनं भवति। ते इतः अग्रे, नाम अयं तु अधिकारः अस्ति। यद्यपि अस्मिन् सूत्रे तेषां पूर्ववर्तिनाम् अधिकाराणां प्रयोजनं तथा न स्यात्, सर्वेषां न स्यात्, केषाञ्चित् तु स्यात्, परन्तु इतः अग्रे तेषामपि अनुवर्तनम् अस्माभिः बोध्यं भविष्यति। तत्र व्याख्याता किं कथयति इति पश्यामः। आदौ कथयति अथ पञ्चमाध्यायः। अस्माभिः चतुर्थः अध्यायः पठितः। तस्य भवेश्छन्दसि इत्यतः आरभ्य अन्तिमपादस्य कानिचन सूत्राणि न पठितानि। तानि तत्र वेदप्रकरणे, वैदिकप्रकरणे पठिष्यन्ते यद्यपि, परन्तु तत्र सद्यः तावत् तत्र चतुर्थाध्यायः तद्धितविषये अस्माभिः पठितः इति तु वयं वक्तुं शक्नुमः। समीचीनं। तर्हि तत्र पञ्चमाध्यायस्य अधुना आरम्भः भवति। पञ्चमाध्यायस्य प्रथमपादस्य प्रथमम् इदं सूत्रं वर्तते।
तर्हि भवन्तः सामान्येन इदं चिन्तयितुं शक्नुवन्ति यत् तद्धितस्य अस्माभिः अर्धात् किञ्चित् न्यूनः भागः समापितः वर्तते। यतः पञ्चमाध्यायः समग्रोऽपि तद्धितसम्बद्धः वर्तते। अतः अस्माभिः इदानीं पञ्चमाध्याये तद्धितव्यवस्था पञ्चमाध्यायस्था तद्धितव्यवस्था पठनीया वर्तते। समीचीनम्। आम्, व्याख्याता अग्रे प्राक्रीताच्छः इति उक्त्वा कथयति क्रीतशब्दस्तद्धितसूत्रपरः। प्राक्रीताच्छः इत्यस्मिन् सूत्रे क्रीतात् इत्यत्र पञ्चमी या श्रूयते तत्र यः मूलशब्दः कः क्रीत इति शब्दः, सः शब्दः तद्धितसूत्रपरः भवति इति। तदाह तेन क्रीतम् इति मूले पश्यन्तु। तेन क्रीतम् इत्यतः प्राक्छोदिः क्रियते इति। तेन क्रीतम् इति सूत्रम् अस्य एव अध्यायस्य, कस्य? पञ्चमाध्यायस्य, अस्य एव पादस्य, कस्य? प्रथमपादस्य, पञ्चमाध्यायस्य प्रथमपादस्य 37 सूत्रं भवति। किं? तेन क्रीतम् इति। तत्र उच्यते तेन क्रीतं व्याख्यातारं पश्यतु। तेन क्रीतम् इत्यतः प्राक् येषु सूत्रेषु अर्थाः एव निर्देक्ष्यन्ते न तु प्रत्ययाः तेषु छः इति उपस्थितं भवति इति यावत्। एवं खलु? एषा व्यवस्थापि अस्माकं कृते नूतना नास्ति। प्रथमः अधिकारः पठितः अणधिकारः, द्वितीयः अधिकारः पठितः ठगधिकारः, तृतीयः अधिकारः पठितः यदधिकारः। तत्र सर्वत्रापि इतः प्राक्तने अधिकारत्रये वयम् एतद् खलु दृष्ट्वा आगताः स्मः। नाम तस्य महोत्सर्गे अथवा महोत्सर्गाधिकारे यत्र केवलशब्दाः एव पठिताः, तत्र न केवलाः अर्थाः एव पठिताः वर्तन्ते। येषु ये अर्थाः एव निर्दिक्ष्यन्ते, न तु प्रत्ययाः। परन्तु प्रत्ययास्तु न पठिताः। तर्हि तत्र शब्देभ्यः सहसा औत्सर्गिकः प्रत्ययः एव भवति। विशेषेण उक्तः प्रत्ययस्तु तस्य औत्सर्गिकस्य अपवादः भवति इति यथा पूर्वं सर्वत्रापि दृष्टं तद्वद् अत्रापि। तर्हि अत्रापि तेन क्रीतम् इत्यतः पूर्वं सूत्रेषु ये अर्थाः उक्ताः वर्तन्ते तेषु छ प्रत्ययः स्वयमेव गत्वा उपस्थितः भविष्यति अथवा उपस्थितं छ प्रत्ययः उपस्थितः भवति इति। तेषु छ इत्युपस्थितं भवति, नाम छ प्रत्ययः उपस्थितः भवति इति भावः। एवं खलु? छ इति उपस्थितम् इति व्याख्यात्र नपुंसकलिङ्गे उक्तं खलु? तर्हि तत्र छ इत्यनेन शब्दस्वरूपम् अथवा वर्णस्वरूपम् अध्याहार्यं छ इत्याख्यम् अथवा इत्येतद् वर्णस्वरूपं तत्र गत्वा उपस्थितं भवति इति भावः। समीचीनम्। अकारसहितः अयं छ इति प्रत्ययः इत्यपि बुद्धौ स्थापनीयः। अतः छ इति व्यञ्जनस्य स्थाने आयने ईनीयः इत्यनेन इयादेशः भवति इत्यपि वयं जानीमः। ततश्च तत्र छकारोत्तरवर्ती यः अकारः भवति सः तु तस्मिन् इय इत्यस्मिन्नेव आगत्य सम्मिलितो भवति। सम्यक्। तर्हि छस्य अधिकारः क्व यावत् वर्तते इत्यपि अस्माभिः स्पष्टीकृतं। तेन क्रीतम् इति सूत्रात् पूर्वं छाधिकारः भवति इति भावः। एवं किल? इदानीम् अत्र अग्रिमं सूत्रमुच्यते। अग्रे सूत्रं वर्तते उगवादिभ्यो यत् इति। तत्र उगवादिभ्यः इति एकं पदं भवति। पञ्चमी विभक्तेः बहुवचनान्तं
तत्पदं भवति। तत्र उश्च गवादयश्च गौः आदिः येषां ते गवादयः तेभ्यः गवादिभ्यः। ततः अग्रिमः विग्रहः कथं कर्तव्यः? उश्च गवादयश्च, एवं खलु? उगवादयः तेभ्यः उगवादिभ्यः, एवं रीत्या तत्र विग्रहः उच्यते, एवं खलु? यत् नाम यत् इति प्रथमान्तं, नाम प्रथमान्तं पदं भवति इति भावः। विधीयमानं प्रथमान्तं भवति। समीचीनं। प्रकृतसूत्रं प्रति प्रत्ययः परश्च ज्ञाप्रातिपदिकात् तद्धिताः समर्थानां प्रथमान्त्वा इत्येतत् सर्वमपि अनुवर्तते। तत्र व्याख्याता कथयति मूले, पश्यन्तु किं कथयति? प्राक् क्रीतात् इत्येव, नाम यथा प्राक्रीताच्छः इत्यत्र पठितः छ प्रत्ययः तेन क्रीतम् इति पञ्चमाध्यायस्य प्रथमपादस्य 37 सूत्रात् पूर्वम् अधिकारं वहति। तद्वदेव इदमपि, नाम उगवादिभ्यः यत् उ इत्यस्य अर्थः वक्ष्यते अग्रे उवर्णान्तेभ्यः। गवादिभ्यः नाम गवादिगणे पठिताः ये शब्दाः वर्तन्ते तेभ्यः शब्देभ्यः तत्र यत् इति प्रत्ययः भवति इति तत्र सूत्रस्य अर्थः वक्ष्यते, अग्रे वक्ष्यते, मूलेपि वक्ष्यते। तर्हि कथयन्नस्ति तदेव व्याख्यातरा किमुक्तम्? उश्च गवादयश्च इति द्वन्द्वात् पञ्चमी, तत्तु अस्माभिः दृष्टमेव, नाम उगवादिभ्यः इति द्वन्द्वात् पञ्चमी विभक्तिः वर्तते इति इत्यर्थः। समीचीनं। ततः अग्रे तत्र कथयति व्याख्याता उवर्णान्तादिति। मूले सूत्रार्थं पश्यन्तु। उवर्णान्तात् अयमर्थः कुतः लब्धः? उ इत्येतस्मात् लब्धः वा न वा? उ इति एकः वर्णः वर्तते खलु, तस्मात् अयमर्थः लब्धः। कः? उवर्णान्तात् इति। अपि च किमुक्तं मूले? गवादिभ्यश्च, नाम गवादिगणे केचन शब्दाः पठिताः तेभ्यः च शब्देभ्यः यत् इति प्रत्ययः भवति। अपि च अस्य अवधिः, नाम अस्य अपि, नाम अयं यत् अपि अस्यापि अधिकारः क्व यावत् वर्तते? तेन क्रीतम् इत्यतः पूर्वम् अस्यापि अधिकारः वर्तते। अर्थात् ततः पूर्वं यदि क्वापि केनापि सूत्रेण तत्र उवर्णान्तः शब्दः निर्दिश्यमानः वर्तते, तर्हि तस्मात् उवर्णान्तात् शब्दात् तत्र यत् प्रत्ययः वक्तव्यः। समीचीनम्। अथवा गवादिगणे पठितेभ्यः शब्देभ्यः कश्चन अर्थविशेषः अग्रे उक्तः यदि तस्य शब्दस्य पाठं कृत्वा, तर्हि तत्रापि यत् प्रत्ययः भविष्यति इति एतेन सूत्रेण उच्यते। समीचीनम्। अयं प्रथमः उत्सर्गः यः अत्र आरब्धः छ इति, तस्य अपवादः भवति, एवं किल? आम्, ये तु शब्दाः उकारान्ताः न भविष्यन्ति अस्मिन् छाधिकारे, छप्रत्ययाधिकारे, एवं खलु? ये तु उकारान्ताः न भविष्यन्ति, न च गवादिगणे पठिताः शब्दाः ते भविष्यन्ति। ते शब्दाः अपि च न च तेभ्यः किमपि प्रत्ययान्तरं तत्र उदाहृतं न यदि भविष्यति, तर्हि तादृशाः शब्दाः तत्र प्राक्रीताच्छः
इत्यनेन एव इति उत्सर्गेण एव छ प्रत्ययं प्राप्स्यन्ति। यदि तु उकारान्तः सः शब्दः अथवा गवादिगणे वा पठितः सः शब्दः तर्हि तु तेषां पाठः तत्र तर्हि तेभ्यः एषः यत् प्रत्ययः एव भविष्यति। अत्र छ प्रत्ययं प्रबाध्य। तर्हि प्रकृते वस्तुतः सर्वस्मै नाम अन्येभ्यः प्रत्ययेभ्यः उत्सर्गद्वयम् इदं मन्तव्यं, किं छ प्रत्ययः यत् प्रत्ययश्च। परन्तु अनयोः उत्सर्गयोः अपि तत्र बाध्यबाधकभावः अग्रे भवितुम् अर्हति। कदाचित् छ प्रत्ययः प्राप्तश्चेत् उगवादिभ्यो इत्यनेन यत् प्रत्ययः अपि कृतः क्वचित् स्यात्। अथवा अपि च क्वचिद् विकल्पेनापि भविष्यतः एतौ द्वावपि छ प्रत्ययः यत् प्रत्ययश्च क्वचिद् विकल्पेनापि भविष्यति। अतः तादृशानि यानि स्थलानि आगमिष्यन्ति तत्र सूत्रकारः स्वयमेव वदिष्यति। तत्र वा इति उक्त्वा वा विकल्पेन एवं रीत्या सः स्वतः एव कथयिष्यति। अतः अयम् अस्य सूत्रस्य अर्थः भवति। उवर्णान्तात् गवादिभ्यः च यत् स्यात् छस्यापवादः नाम छ प्रत्ययस्य अयम् अपवादः भवति इति भावः। समीचीनम्। अग्रे उच्यते यत् स्यात् छस्यापवादः। एषः विषयः बुद्धौ स्थापनीयः, उक्तः एव। अयं यत् छस्य अपवादभूतो भवति। व्याख्यात्र अत्र किमपि उच्यमानं वर्तते, किं प्रातिपदिकविशेषणत्वात् तदन्तविधिः इति। किम् अस्ति प्रातिपदिकम् इत्यस्य विशेषणम्? उ इति यत् सूत्रे पठितं वर्तते। उ इति एवं खलु? तर्हि उ इति प्रातिपदिकम् अस्ति खलु? नैव, उ इति विशेषणं वर्तते खलु? तत् प्रातिपदिकम् इत्यनेन सह विशेष्यते। अतः तदन्तविधिः भवति। अतः एतादृशः अर्थः आगच्छति। कः? उवर्णान्तात् इति एतादृशः अर्थः अतः एव तत्र लब्धो भवति इति भावः। समीचीनम्। ततः कथयन्नस्ति अग्रे पश्यन्तु। उगिदवर्णग्रहणवर्जम् इत्युक्तेः प्रत्ययविधावपि तदन्तविधिरिति भावः। न अत्र तदन्तविधिः कथं कृतः? उवर्णान्तादिति कथं तदन्तविधिः कृतः? एवं खलु? यत् प्रत्ययः तद्धितप्रत्ययः खलु उगवादिभ्यो यत् इत्यनेन कर्तव्यः। तर्हि समासप्रत्ययविधौ प्रतिषेधः अस्माभिस्तु एवम् उक्तं पूर्वम् अथवा एवं पठितं वर्तते प्राक्, वा न वा? इति समासप्रत्ययविधौ निषेधः वक्तव्यः। कस्याः प्रत्यय समासप्रत्ययविधौ प्रतिषेधः नाम तदन्तविधेः प्रतिषेधः वक्तव्यः। तथा चेत् अत्र प्रत्ययविधिः कः? नाम कः प्रत्ययः विधीयते? यत् इति प्रत्ययः विधीयते। केन विधीयते? तत्र उगवादिभ्यो यत् इत्यनेन विधीयते। एवं खलु? तर्हि एषः यत् इति प्रत्ययः केवलात् उ इत्यस्मादेव स्यात्, न तु उकारान्तात् शब्दात्, वा न वा? अयम् उकारादेशः नैव। अयम् उ इति अयं यत् इति प्रत्ययः उ इत्यस्मादेव स्यात्। यतः उगवादिभ्यः इति खलु उक्तं वर्तते। अतः उ इत्यस्मादेव यदि स्यात् तर्हि अपेक्षितानि रूपाणि लप्स्यन्ते वा? न। अपेक्षितानां रूपाणां प्राप्तिः न भविष्यति। तर्हि अत्र तदन्तविधिः परिज्ञाप्यते। नाम अत्र उवर्णान्तात् यत् प्रत्ययः इति वक्तव्यम्। न तु केवलात् उ इत्यस्मात् यत् प्रत्ययः। कुतः? यतः तत्र प्रत्ययविधौ तदन्तविधेः प्रतिषेधः भवति इति यदुक्तं तस्यापि तत्र अपवादः अस्ति।
एवं खलु उगितवर्णग्रहणवर्जम् इति खलु उच्यते, तदेव समारेयन्नस्ति। उगितवर्णग्रहणवर्जम् इत्युक्तेः प्रत्ययविधावपि तदन्तविधिर्भावः इति। प्रत्ययविधावपि तदन्तविधिः भवतु एतदर्थं खलु तत्र येन विधिस्तदन्तस्य च इत्यत्र तृतीयं वार्तिकम् आरभ्यते। आदौ उच्यते येन विधिस्तदन्तस्य, तदनन्तरम् उच्यते तत्र नाम समासप्रत्ययविधौ तदन्तविधिः न भवति इत्युच्यते। परन्तु उगितवर्णग्रहणवर्जम् तत्र नाम प्रत्ययविधानार्थं तत्र यदि क्वापि वर्णग्रहणं केवलं कृतं वर्तते तत्र तु तदन्तविधेः निषेधः न भवति, अपि तु तदन्तविधिः भवत्येव। तदन्तविधेः निषेधस्य निषेधः भवति, अतः तदन्तविधिः भवत्येव। अतः प्रकृते उवर्णान्तात् इति एतादृशः अर्थः लभ्यते इति भावः। सम्यक्। अत एव तत्र उक्तं किं मूले पश्यन्तु, उगितवर्णग्रहणवर्जम् इत्युक्तेः प्रत्ययविधावपि तदन्तविधिरिति भावः इति तत्र आशयः स्पष्टः कृतः। मूले च उक्तः अर्थः तथा कथं लब्धः अथवा तथा कथम् आयातं, कथम् अत्र तदन्तविधिः भवति, तस्याः पुनः निषेधः भवति इति सर्वं प्रकृते प्रतिपादितम्। तर्हि इतः अग्रे किं कथ्यते पश्यन्तु। इदमपि सूत्रं प्राक्रीतात् वक्ष्यमाणसूत्रेषु प्रत्ययविशेषानुपादाने उपतिष्ठते इति। नाम तद् प्राक्रीताच्छ इत्यतः पूर्वं नाम तेन तेन क्रीतम् इत्यतः पूर्वं वक्ष्यमाणेषु प्रत्ययविशेष अनुपादाने उपतिष्ठते। नाम तत्र अग्रे तेभ्यः शब्देभ्यः प्रत्ययविशेषः यदि न विहितः स्यात् अस्मिन् प्रकरणे, तर्हि तत्र तेभ्यः शब्देभ्यः अयं यत् प्रत्ययः तत्र स्थास्यति। चिन्तयन्तु, कोऽपि उकारान्तः शब्दः पठितः सूत्रे, अर्थोपि पठितः, परन्तु कः प्रत्ययः भविष्यति इति न पठितं। तर्हि उगवादिभ्यो यत् इत्यनेन तत्र यत् इति प्रत्ययः भविष्यति। एवं खलु। अपि च गवादिगणे क्वचित् शब्दः पठितः, यद्यपि गवादिगणे पठिताः शब्दाः तु गवादिगणे एव पठिताः, परन्तु तत्र पठिताः क्वचित् शब्दाः यदि अग्रे पठिष्यन्ते विशिष्टे कस्मिंश्चित् अर्थे, तर्हि तेभ्यः अपि यत् प्रत्ययः उगवादिभ्यो यत् इत्यनेन एव भविष्यति। यदि तत्र प्रत्ययविशेषः कोऽपि न निर्दिष्टः भवति तर्हि समीचीनम् इति। एतावता सूत्रस्य अर्थः कथं लब्धः इति अस्माभिः स्पष्टीकरणं कृतम्। इदानीं गवादिगणे के शब्दाः भवन्ति तदपि एकवारं वयं पश्यामः। इति चेत् तत्र शब्दाः भवन्ति एवं: गो, हविस्, अक्षर, विष, बर्हिस्, अष्टका, स्खदा, युग, मेधा, सृच, नाभिनभञ्च, शुनः सम्प्रसारणं वा च दीर्घत्वं तत्सन्नियोगेन चान्तोदात्तत्वम् ऊधसोनं च इति अयं गवादिगणः वर्तते। समीचीनम्। तर्हि सूत्रस्य अर्थः स्पष्टः। इदानीम् उदाहरणानि वर्तन्ते द्रष्टव्यानि। यद्यपि तत्र मूले उवर्णान्तस्य उदाहरणानि अथवा गवादिगणे पठितानां च शब्दानाम् उदाहरणानि न दत्तानि वर्तन्ते। तानि दास्यन्ते, अग्रे दास्यन्ते। तस्मै हितमिति सूत्रं पठिष्यते खलु, तत्र दास्यते। तत्र उवर्णान्तस्य उदाहरणं शङ्कव्यम् इति दीयते। शङ्कु इति शब्दात् यत् प्रत्ययः भवति तस्मै हितम् इत्यस्मिन् अर्थे शङ्को य ओकारस्य अवादेशः, तत्र उकारस्य ओकारादेशः केन ओर्गुणः इत्यनेन तस्य अवादेशः शङ्क अव् य शङ्कव्य इति रूपं तत्र सिद्धं भवति।
सु पूर्वरूपादिकं विधाय शङ्कव्यम् इति लभ्यते। एवमेव अग्रे च तत्र किमित्युच्यते, गवादिगणे पठितात् गव्यम् इति उदाहरणं तत्र दीयते। अतः तत्र प्रथमः एव शब्दः गो इति पठ्यते, तस्मात् यति सति गव्यम् इति रूपं सिद्धं भवति। सम्यक् वान्तो इ प्रत्ययेन अवादेशः भवति, अतः गव्यम् इति सिद्ध्यति। समीचीनं। तर्हि तस्य उदाहरणानि अग्रे, नाम यत्र अर्थः कथयिष्यते तस्मै हितम् इत्यत्र, तत्र अस्य उदाहरणानि प्रदास्यन्ते उगवादिभ्यो यत् इत्यस्य सूत्रस्य। अधुना तावत् अग्रे तत्र अस्मिन् गणपाठे द्वित्राणि यानि गणसूत्राणि पठितानि वर्तन्ते। कस्मिन् गणे? गवादिगणे। तेषां गणसूत्राणां विषये चर्चां कुर्वन्नस्ति ग्रन्थकारः। तत्र कथयति सः, पश्यन्तु, नाभिनभञ्च इति मूले पश्यन्तु, नाभिनभञ्च गणसूत्रं खलु वर्तते। व्याख्याता कथयन्नस्ति गवादिगणसूत्रं, नाम गवादिगणे पठितम् इदं किञ्चन गणसूत्रं भवति इत्यर्थः। सम्यक्। अग्रे कथयति, नाभिशब्दः नभादेशं यत्प्रत्ययञ्च प्राप्नोति इत्यर्थः। नाम नाभि इति शब्दः यः वर्तते तस्य स्थाने नभ इति अकारान्तः एषः आदेशः भवति इति स्मर्तव्यम्। नभ इति आदेशः भवति, अपि च तत्र यत् प्रत्ययञ्च प्राप्नोति, नाम तस्य तस्मात् यत् इति प्रत्ययोऽपि भवति इति अर्थः उच्यते। नभ्यः अक्षः इति नैव उदाहरणमिदं, नभ्यः अक्षः। तर्हि अत्र विग्रहः कथं क्रियते? नाभये हितम् अथवा नाभये हितः, सः नभ्यः। कः सः? अक्षः। अक्षः इत्यस्य विशेषणं भवति नभ्यः इति। तर्हि नाभि इत्यस्मात् शब्दात् इकारान्तात् तत्र यत् इति प्रत्ययः भवति उगवादिभ्यो यत् इत्यनेन। तदनन्तरं तत्र नाभि इत्यस्य शब्दस्य स्थाने नभ इति आदेशः भवति। नभ य, तदनन्तरं यस्य इत्यनेन भकारोत्तरवर्तिनः अकारस्य लोपः भवति। नभु य, नभ्य, एवं खलु। अक्ष इत्यस्य विशेषणम् इति कृत्वा तत्र सुप्रत्ययः सस्य ऋत्वम् उत्वं गुणः पूर्वरूपादिकञ्च विधाय नभ्योक्षः, नाम अक्षः इति यदि परतः स्वीकुर्मः। यदि केवलः नभ्यः इत्येव प्रयोगः साधनीयः तर्हि तु क्लेशः नास्ति। नाभिशब्दस्य स्थाने एतेन गणसूत्रेण नभ इति आदेशः, ततश्च तत्र यत् इति प्रत्ययः तु क्रियते एव, यस्य इत्यनेन भकारोत्तरवर्तिनः अकारस्य लोपः भवति। नभुय नभ्य इति रूपं तत्र सिद्धं भवति। सम्यक्। तदेव अस्य अर्थं कथयन्नस्ति, नाम कः अर्थः अस्य ज्ञेयः। व्याख्याता कथयन्नस्ति, यत्र अक्षदण्डः प्रवेश्यते, एवं खलु, तच्च यत्र अक्षदण्डः प्रवेश्यते तच्चक्रमध्यगतच्छिद्रं नाभिः इत्युच्यते इति। नाम यत्र यस्मिन् चक्रे अक्षदण्डः प्रवेश्यते, नाम अक्षदण्डस्य प्रवेशः कार्यते, तच्चक्रमध्यगतच्छिद्रं, नाम चक्रस्य मध्ये छिद्रं भवति एकं, यस्मात् तस्य अक्षदण्डस्य अस्माभिः प्रवेशः कार्यते रथस्य स्थैर्याय। छिद्रं नाभिरित्युच्यते, तस्य नाभिः इति नाम भवति, खलु। तस्मै हितः अक्षदण्डः, खलु। कः? नभ्यः इति कथयति। सः हि अनुगुणत्वात् नाभये हितः, सः दण्डः, नाम अक्षदण्डविशेषः यः वर्तते सः नाभये
हितः वर्तते इति। नाम तदेव रथचक्रस्य यः छिद्रविशेषः अत्र नाभिपदवाच्यः, नाम नाभिः इति शब्देन पदेन वा उच्यमानः वर्तते, सः तदर्थं नाम हितकरः वर्तते, हितः वर्तते, अतः सः नभ्यः वर्तते। अतः तस्मिन्नेव अर्थे प्रकृते हितार्थे नाम हितादयः अर्थाः तु अग्रे वक्ष्यन्ते, पठिष्यन्ते अग्रे। सद्यस्तु तत्र उगवादिभ्यो यत् इत्यनेन यत् प्रत्ययः क्रियते तावदेव। एवं खलु। तर्हि तत्र कुतः इदं सूत्रं गणसूत्रं गणे तत्र गवादिगणे पठितम्, अतः तेन अत्र सर्वापि व्यवस्था अस्माभिः ज्ञातव्या भवति। सम्यक्। ततः आम्, अस्मिन् उदाहरणे अयमेव विशेषः कथयति। तस्मै हितः अक्षदण्डः सः हि अनुगुणत्वात् नाभये हितः। अनाभये नाम रथचक्रमध्यगतः छिद्रविशेषः यः वर्तते तस्य कृते हितकारः वर्तते। हितः कुतः नाम तदेव तस्य तत्र स्थापनेन चक्रं सुचारुतया प्रचलति, तत्र यत्किमपि विघ्नं न भवति। अथवा कस्यापि वृषभाणां वा अथवा नैव अश्वानां वा चालकस्य वा तत्र अतिरिक्तः श्रमः न भवति। तत् सुचारुतया सरलतया स्मूथ्लि इति यदा आङ्ग्लभाषायां वदामः तथा इदं चक्रं प्रचलति। उक्तं खलु किं नभः तेषां यत् प्रत्ययं प्राप्नुयात् नभ्यः अक्षः तस्मै हितम् अक्षदण्डः, तस्मै हितम् अक्षदण्डः तत्र नभ्यः भवति इत्यर्थः। तत्र सः नाभये हितः वर्तते, सः अक्षदण्डः, अतः सः नभ्यः वर्तते इति भावः। अस्तु, इति एकम् अत्र उदाहरणम् अस्माभिः साधितम्। तत्र अग्रे किं कथयति तत् पश्यामः। अग्रे कथयति नभ्यम् अञ्जनम् इति कथयन् अस्ति। समीचीनम्। तत्र अपि नाम अत्रापि अस्माभिः रूपं तु इदमेव साधनीयं, नभ्यं। पूर्वं तत्र नभ्यः इति साधितः प्रयोगः, प्रकृते तु नभ्यम् इति प्रयोगः साधनीयः वर्तते। तत्र नाभिः शब्दात् यत् प्रत्ययः नाभिः इत्यस्य स्थाने नभ इति आदेशः, नभ य, पुनः बकारोत्तरवर्तिनः अकारस्य लोपः भवति, नभु य नभ्य, सुप्रत्ययः सस्य सति नभ्यः इति रूपं च तत्र सिद्धं भवति। एवं किल। पूर्ववदेव यथा पूर्वं साधितं तद्वदेव अत्रापि सिद्धं भवति, नान्यः विशेषः यः कोऽपि अत्र, परन्तु अर्थे भेदः वर्तते। यथा मूले पश्यन्तु कस्य तत्र विशेष्यपदं किं दत्तम्, अञ्जनम् इति दत्तं वर्तते विशेष्यपदम्। इदम् अञ्जनं नाभ्यं वर्तते, क्षन्तव्यं नभ्यं वर्तते। अतः अग्रे कथयति नाभेः अञ्जने, ततः पूर्वमुक्तम् अञ्जनं तैलसेकः। एवं खलु। नाम तत्र नाभिः भागः यः वर्तते, अत्र नाभिशब्दः मनुष्यस्य अङ्गवाचकः न गृहीतः वर्तते, तदेव रथचक्रविशेषस्य मध्ये अक्षस्थितः छिद्रविशेषः यः वर्तते सः नाभिः इत्युच्यते। तर्हि तत्र उच्यते अञ्जनं तैलसेकः। तैलेन सेकः, सेकः नाम लेपनविशेषक्रिया, छिड्काव् इति हिन्द्यां कथयामः। अतः तैलेन तत्र तैलस्य सेकः अथवा तैलेन सेकः यः क्रियते सः अञ्जनम् इत्युच्यते।
अग्रे उच्यते नाभेः अञ्जने कृते नाभेः अञ्जनं यदा क्रियते तत्र प्रोतं चक्रं सुपरिवर्तनं भवति तत्र प्रोतम् अपि यत् चक्रं वर्तते प्रोतम् अर्थात् खचितं चक्रं तेन युक्तम् इति इत्यर्थः खलु नाभिरञ्जने कृते तत्र प्रोतं चक्रं नाम तेन संयुक्तं संलिप्तं चक्रं केन अञ्जनेन संयुक्तं चक्रं यद् भवति तद् सुपरिवर्तनं भवति नाम तस्य परिवर्तनं नाम चलनं वर्तुलाकृत्य अग्रे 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 गमनं यद्भवति तद् सौकर्येण सम्भवति इति भवति इति नाभेः परिवर्तनात्मककार्यक्षमताधायकत्वात् एवं खलु नाम नाभेः परिवर्तनात्मककार्यक्षमता या वर्तते तस्याः कार्यक्षमतायाः आधायकत्वम् अस्मिन् अञ्जने भवति एवं खलु तर्हि उच्यते कार्यक्षमताधायकत्वात् अञ्जनं नाभये हितं नाम इदम् अञ्जनं नाभये हितं वर्तते अतः इदम् अञ्जनं नाभ्यम् अञ्जनं वर्तते अर्थस्तु अग्रे वक्ष्यते तस्मै हितम् इति इत्युक्तमेव यतः छाधिकारस्थः सः अर्थः वर्तते अतः तस्य अर्थस्य सम्बन्धः अत्रापि वर्तते स्यात् नाम तत्सूत्रम् अग्रे सम्यक् अग्रे कथति अत्र शरीरावयवविशेषवाची नाभिशब्दो न गृह्यते एवं खलु मानवस्य अथवा यस्य कस्यापि पशूनामपि नाभिस्तु भवत्येव तेषाम् अवयवविशेषवाची नाभिशब्दः यः वर्तते सः अत्र न गृह्यते परन्तु तदेव रथचक्रमध्यगतच्छिद्रविशेषः यस्मिन् अक्षदण्डः स्थाप्यते सः अत्र नाभिपदवाच्यः वर्तते कथयति अग्रे नाम कथमिदमुच्यते यत् मानवस्य नाभिः अत्र अथवा शरीरावयवभूतः नाभिः यत्र न गृह्यते इति कथमुच्यते इति तत्र कथयति अग्रे भाष्ये रथनाभेः एव ग्रहणात् इति अभिप्रेत्य आह न भाष्ये रथनाभेः एव अत्र ग्रहणं कृतं वर्तते इति अभिप्रेत्य आह किमाह रथनाभे वेदम् इति रथनाभावे वेदम् इति मूले पश्यन्तु रथनाभौ एव इदम् रथनाभेः अर्थे गम्यमाने एव इदम् उच्यते नाम एषा व्यवस्था नाभेः नभञ्च इत्यनेन सूत्रेण या उच्यमाना वर्तते सा अत्र अस्ति इति शरीरगतनाभिविषयेन उच्यते रथचक्रगतनाभिविषये एषा सर्वापि व्यवस्था अत्र उच्यमाना वर्तते अर्थात् नभ्यं वा इति रूपं निर्मीयमाणं वर्तते इति भावः समीचीनम् तर्हि जिज्ञासा जायते यद् अस्माकं शरीरावयवगतनाभिः वर्तते तत्रापि एतादृशविवक्षया किं रूपं स्यात् एवं खलु यथा तत्रापि कदाचित् तैलाभ्यञ्जनं वा अथवा किमपि कस्यचित् पदार्थविशेषस्य तत्रापि लेपनं क्रियते वा रोगविशेषे वा अथवा शरीरस्य तत्र चिकित्साविशेषे वा अतः तत् कथयति शरीरावयवविशेषवाचिनाभिशब्दात् तु एवं खलु शरीरावयवाद्यतिथि वक्ष्यमाणः केवलः यत् न तु नभादेशः इति भावः तत्र तु अग्रे शरीरावयवाद्यत् इति वक्ष्यते तेन सूत्रेण यत् प्रत्ययः वक्ष्यते तत्र नाभ्यम् इति रूपं साधयिष्यते नाभये हितं नाभ्यं एवं खलु तर्हि तदग्रे वक्ष्यते तत्र तु नाम तदेव शरीरावयवाद्यति इत्यनेन विशेषेण तत्र यत् प्रत्ययः वक्ष्यते समीचीनं प्रकृते तु नाभिनभञ्च इत्यत्र उवादिभ्यः इत्यनेन यः यत् उच्यमानः वर्तते नाम तस्मिन् गवादिगणे इदं सूत्रं खलु नाभिनभञ्च च ग्रहणेन तत्र यत् प्रत्ययः अपि स्वीक्रियते अतः अयं तु रथचक्रगतमध्यछिद्रविशेषस्य कृते इदं नाम सर्वमपि उच्यमानं वर्तते सम्यक् तर्हि उच्चारणेन एव प्रयोगश्रवणेन एव ज्ञातव्यं नभ्यम् अर्थात् रथचक्राय
रथचक्रछिद्राय प्रयुक्तः शब्दविशेषः, प्रयुक्तः नाभि इति शब्दः, तस्य कृते यत् हितं तन्नभ्यं भवति। नाभ्यम् इति यदग्रे पठिष्यते, नाम शरीरगतनाभिः यः वर्तते तस्य कृते तत्र यत् प्रत्यये सति नाभ्यम् इति प्रयोगः उच्यते। तस्य हितं नाम तन्नाभये हितं नाभ्यम् इति भवति। तद् नभ्यं नाभ्यम् इति रूपभेदेनैव अस्माभिः सः विषयः तावान् तत्र भवति ज्ञातव्यः इति कश्चन विशेषः। समीचीनम्। शरीरावयवाद्यते इति वक्ष्यमाणः केवलः यत् न तु नभादेश इति भावः एव। तर्हि अस्मिन् गणसूत्रे एतावान् विशेषः वर्तते। अग्रे अत्र गणसूत्रान्तरं वर्तते, तच्च गणसूत्रम् अधुना अस्माभिः वर्तते द्रष्टव्यं। तच्च एवं किं मूले पश्यन्तु, शुनः सम्प्रसारणं वा दीर्घत्वम् इत्यस्ति। तत्र शुनः इति श्वन् इत्यस्य सप्तमी षष्ठीविभक्तेः एकवचनं भवति। सम्प्रसारणम् इति प्रथमान्तं, शुनः सम्प्रसारणं, वा इति अव्ययपदं, च इति अव्ययपदं, दीर्घत्वम् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनं भवति नपुंसकलिङ्गे। अस्तु, त्वप्रत्ययान्ताः नपुंसके भवन्ति इति पठिष्यते अग्रे। पूर्वमपि असकृतश्रुतं वर्तते अस्माभिः तत्प्रसङ्गे। अस्तु, व्याख्याता कथयति गवादिगणसूत्रमिदं, नाम गवादिगणे इदमपि एकं गणसूत्रं तत्र पठितं वर्तते इति। अर्थः कः अस्य सूत्रस्य इति चेत् अग्रे कथयति, श्वन् शब्दात् यत् स्यात्, नाम श्वन् इत्यस्मात् शब्दात् यत् इति प्रत्ययः भवति, प्रकृतेः सम्प्रसारणं, प्रकृतिः च या वर्तते तस्याः सम्प्रसारणं भवति इत्यर्थः। सम्यक्। तस्य सम्प्रसारणस्य पाक्षिकं दीर्घत्वम् इत्यर्थः। नाम सम्प्रसारणं यत् कृतं भवति तस्य पाक्षे, नाम एकस्मिन् पक्षे दीर्घः भवति, अपरस्मिन् पक्षे दीर्घः न भवति इति भावः। सम्यक्। ततः अग्रे अत्र उदाह्रियते शून्यं शून्यं रूपद्वयं साधनीयं वर्तते। अतः शून्यम् इत्यपि भवति, शून्यम् इत्यपि तत्र भवति। सम्यक्। ततः तत्र विग्रहः उच्यते। पश्यन्तु, मूले व्याख्यायां पश्यन्तु, शुने हितम् इत्यर्थः। व्युत्पत्तिः तथा प्रदर्श्यते, कदाचित् तदेव व्युत्पत्तिपरकः अर्थः अपि स्वीक्रियते, कदाचित् तत्र अस्माभिः गोलाकारः सङ्ख्यावयवविशेषः शून्यत्वम्, अद्यत्वे ज़ीरो इति नाम्ना यद् व्यवह्रियते, तस्य तु अत्र अर्थः अस्माभिः रूढार्थः स्वीकर्तव्यः तस्मिन् अर्थे। परन्तु कश्चन श्वा वर्तते तस्मै हितं चेत् तत्तु शून्यं शून्यं, तत्र तु शुनकार्थः अत्र अस्माभिः स्वीकर्तव्यः भवति। सम्यक्। तर्हि कथयति, नाम तर्हि तत्र किं शुने हितमिति विग्रहः, शुने इति श्वन् इति शब्दस्य चतुर्थी विभक्तेः एकवचनं भवति इति वयं जानीमः। अतः तत्र श्वन् इत्यस्मात् शब्दात् यत् प्रत्ययः। सम्यक्। श्वन् यत्। ततः अनेन गणसूत्रेण शुनः सम्प्रसारणं वा दीर्घत्वं च, श्वन् इत्यत्र सम्प्रसारणं किं कस्य भवति, इग्गणः सम्प्रसारणं, यणकः वकारः, तस्य स्थाने सम्प्रसारणवर्णः कः, इक्, सः कः आगमिष्यति, यथासङ्ख्यनियमेन उकारः आगच्छति। अतः कथं, श उ अ न य, सम्प्रसारणाच्च इत्यनेन पूर्वरूपं
उ अ अनयोः पूर्वरूपम् अर्थात् उ इत्येव भवति। तर्हि श उ न शुन् य शून्य सु अं पूर्वरूपं शून्यम् इति रूपं सिद्ध्यति। तत्र किमुक्तं मूले शुनः सम्प्रसारणं वा दीर्घत्वं च तस्य दीर्घत्वमपि विकल्पेन भवति इति। नाम किमुक्तं तस्य नाम कस्य सम्प्रसारणस्य पाक्षिकं दीर्घं सम्प्रसारणत्वेन कः लब्धः वर्तते उकारः लब्धः वर्तते तस्य दीर्घं पाक्षिकं नाम एकस्मिन् पक्षे एव दीर्घत्वं भवति अतः शून् य शून्य ततः सु ततः अं पूर्वरूपं च विधाय शून्यम् इति रूपं तत्र भवति सिद्धं सम्यक् इति एतद् गणसूत्रगतः भवति अत्र विशेषः सम्यक्। इदानीं वयम् अग्रिमं गणसूत्रम् अत्र पठामः तच्च भवति एवं कथम् ऊधसो नङ् नैव ऊधसो नङ् च इति वर्तते सम्यक्। ऊधसः षष्ठ्यन्तं पदम् ऊधस् इति शब्दस्य एवं खलु अनङ् अनङ् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तम् एवं खलु च च इति अव्ययपदं भवति कथयति अग्रे व्याख्याता इदमपि गणसूत्रम् इदं गणसूत्रं वर्तते अग्रे उच्यते सूत्रार्थः नाम गणसूत्रस्य अस्य अर्थः कः तद् कथयति तं अर्थं कथयति ऊधशब्दात् कः मूलशब्दः ऊधस् सकारान्तः ऊधशब्दात् अत्र तु सन्धिवशात् शकारः श्रूयते मध्ये ऊधशब्दात् नाम सकारस्यैव श्चुत्वेन शकारपाठं विधाय एवं पठन् अस्ति ऊधशब्दात् इति वस्तुतः ऊधस् इति सकारान्तः एव अत्र ऊधस् इति शब्दः भवति उच्यते ऊधशब्दात् यत् स्यात् नाम ऊधशब्दात् तत्र यत् इति प्रत्ययो भवति प्रकृतेः अनङादेशश्च इत्यर्थः प्रकृतिः च या वर्तते तस्याः अनङ् इति आदेशः भवति नाम ऊधस् इत्यत्र यः अन्ते वर्तते सकारः तस्य स्थाने अनङ् इति आदेशो भवति इति भावः कथयति नाम इति सूत्रार्थः तत्र कथयति आदेशे ङकारः इत् अनङ् इत्यत्र ङकारः इति संज्ञकः भवति अग्रे कथयति नकारात् अकारः उच्चारणार्थः नकारात् यः अकारः अस्ति तत्र सः तु उच्चारणार्थकः वर्तते तर्हि किम् अवशिष्टम् अन् अग्रे च कथयति ङित्वात् अन्तादेशः अयम् अनङादेशः ङित् अतः ङिच्च इति परिभाषया अन्त्यस्य ऊधस् इति शब्दे विद्यमानस्य सवर्णस्य स्थाने एव अयम् अनङादेशो भवति इत्यर्थः सम्यक्। तर्हि उदाह्रियते किम् ऊधन्यः कथं विग्रहः इति चेत् ऊधसे हितम् एवं खलु तत्र ऊधस् शब्दस्य बहवः अर्थाः सन्ति कुण्डोध्नि इत्यादिरूपाणां साधनवेलायाम् अस्माभिः तत्र कुण्डमेव ऊधांसि यस्याः इति विग्रहसमये ऊधस् शब्दस्य विग्रहः दृष्टः आसीत् मन्ये स्त्रीप्रत्ययप्रकरणे इति स्मरामि तदेव गोः स्तनात् उपरि स्थूलभागविशेषः चार्मणः स्थूलभागविशेषः यत्र क्षीरस्य सञ्चयः जायते क्षीरनिष्कासनानन्तरं रिक्तं भवति तस्य कृते प्रायः ऊधस् इति शब्देन व्यवहारः क्रियते इति अहं स्मरामि विशेषाय तु भवद्भिः कोशः अपि द्रष्टव्यः तर्हि तस्मै ऊधसे हितम् ऊधस् इति सकारान्तात् शब्दात् यत् प्रत्ययः सम्यक् ऊधस् य ऊधसो नङ् च इत्यनेन सूत्रेण तत्र अनङादेशः अपि सकारस्य स्थाने ऊध अन् य अतो गुणित्यनेन पररूपं भवति एवं खलु ऊधन् य मेलनेन ऊधन्य सुप्रत्ययः सस्य ऋत्वे गर्गे सति ऊधन्यः इति प्रयोगः सिद्धः भवति अत्र नस्तद्धित इत्यनेन तद्धित
प्रत्ययपरतः यद्यपि अन् इति टिभागस्य लोपः प्राप्तः भवति, परन्तु ये चाभावकर्मणोः इत्यनेन सूत्रेण प्रकृतिभावः अत्र भवति, अतः अन् इति न लुप्यते, तस्य लोपः न भवति। अतः ऊधन्य इत्येव अत्र श्रूयते इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अत्र अग्रिमं सूत्रं पठामः। अग्रिमं च सूत्रं भवति एवम्। अपि च तद्मया उक्तमेव आसीत् यत् उगवादिभ्यो यत् इत्यत्र उवर्णान्तस्य उदाहरणं गवादिगणपठितानां शब्दानां च उदाहरणं तस्मै हितमित्यत्र अग्रे वक्ष्यते इति। समीचीनं भवतु। सूत्रं वर्तते अग्रे कम्बलाच्च संज्ञायाम् इति। तत्र कम्बलात् इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं च तद्भवति। ततः च इति द्वितीयं पदं वर्तते, अव्ययपदं च तद्भवति। संज्ञायाम् इति संज्ञा इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। समीचीनं। प्रकृते प्राकृताच्छः इति औत्सर्गिकः नैव प्राकृतात् प्राकृताच्छ इत्यस्मात् प्राकृतात् इत्यनुवर्तते, नैव तस्य अपेक्षा नास्ति। एकक्षणम्। उगवादिभ्यो यत् इत्यस्मात् सूत्रात् यत् इत्यनुवर्तते, एवं खलु? अपि च तत्र प्रत्ययः परश्च ज्ञाप्रातिपदिका तद्धितः समर्थानां प्रथमाद्वा इत्येतत् सर्वमपि अनुवर्तते। सम्यक्। प्रायः सूत्रे च ग्रहणसामर्थ्यात् गतसूत्रात् केवलः यदेव अत्र अनुवर्तते। उगवादिभ्यो यत् कम्बलात् च, उगवादिभ्यः कम्बलात् च यत् इति अत्र सम्मिलित अर्थः अवगन्तव्यः सूत्रद्वयस्य। परन्तु अत्र संज्ञायाम् इत्यपि विशेषः वर्तते। समीचीनं। च ग्रहणसामर्थ्यादेव च अत्र यतः एव अनुवर्तनं भवति, नाम अयञ्च यत् तदेव छस्य अपवादः भवति इति अस्माभिः पूर्वं यथा पठितमेव तद् अत्र ज्ञातव्यं। सम्यक्। सूत्रार्थः तत्र उच्यते किं? कम्बलशब्दात् यत् स्यात्, कम्बल इत्यस्मात् शब्दात् यत् इति प्रत्ययः भवति। समीचीनं। प्राक्रीतीयेषु अर्थेषु, नाम क्रीतात् तेन क्रीतम् इति पूर्वं खलु अस्माभिः पठितं, तावत् पर्यन्तम् अस्य अधिकारः भवति। तेन क्रीतम् इत्यतः पूर्वं ये अर्थाः उक्ताः वर्तन्ते तेषु अर्थेषु गम्यमानेषु इत्यर्थः। प्राक्रीतीयेषु अर्थेषु संज्ञायाम् इत्यर्थः। संज्ञा अपि तत्र गम्यमाना स्यात्, संज्ञात्वे सत्येव इदम् इति। एवं खलु? तत्र मूले उक्तं यत् स्यात् तावदेव, शेषपूर्णेन सूत्रार्थः उक्तः तावदेव, यत् स्यात् इति। सम्यक्। तर्हि तत्र अग्रे उच्यते, व्याख्यात्र किम् उच्यते तत् पश्यामः। कम्बल्यम् ऊर्णापलशतमिति कोऽर्थः? कम्बलाय हितम् इत्यर्थः। रूपं किं साधनीयं? कम्बल्यम् इति। त्रिकम्बलाय हितं, हितयोगे चतुर्थी भवति इति वयं जानीमः। अतः कम्बलय अलोपः कम्बल्य सु अम्पूर्वरूपं कम्बल्यम् इति। ऊर्णापलानां शतम् ऊर्णापलशतम् इति। ऊर्णापलं नाम तदेव नाम ऊर्णविशेषः एव। तत्र मेषाणाम् उपरि केशसमूहविशेषः भवति खलु, वस्तुतः केश इति व्यवहारः न तस्य कृते, ऊर्ण् इति व्यवहारः भवति। तस्य कृते ऊर्णापलम् इति उच्यते। तर्हि ऊर्णापलानां शतम्,
ऊर्णापलं नाम तत्र परिमाणविशेषः भवति, नाम एतावत् तत्र एतावत् एतावता ऊर्णा तत्र भवति अथवा ऊर्णं तत्र भवति। तादृशशतसङ्ख्याकाः परिमाणाः परिमाणविशेषाः तद् ऊर्णापलशतम् इत्युच्यते। अतः इदं कम्बल्यम् ऊर्णापलशतं वर्तते, नाम कम्बलाय हितम् इदं वर्तते, कम्बलाय हितं कम्बल्यम्। अतः तस्य कम्बल्यम् इत्यस्य ऊर्णापलशतम् इत्यनेन विशेषविशेषणभावः वर्तते। वस्तुतः रूपं तु अत्र कम्बल्यम् इत्येव वर्तते, साधनीयं। समीचीनं। तत्र प्रत्युदाहरणं दीयते। संज्ञायां किं कम्बलीया ऊर्णा। ऊर्णा इति तत्र स्त्रीलिङ्गे भवति, नाम तत्र तु कम्बलीया ऊर्णा, तत्र तु एषः नाम इदं न भवति, किं संज्ञात्वं नास्ति इति कृत्वा यत् प्रत्ययोऽपि न भवति कम्बलशब्दात्, अपि तु छप् प्रत्ययः भवति। प्रायः गहादित्वात् छप् प्रत्ययः अत्र वक्तव्यः वा इति भाति। परन्तु गहादिभ्यः तस्मै हितम् इत्यस्मिन् अर्थे एव अत्र छप् प्रत्ययः वक्तव्यः। वक्ष्यते अग्रे, गहादित्वात् तु प्रायः न स्यात्। व्याख्यात्रापि तथा नोक्तम्। अतः कम्बलीया इति रूपं तत्र भवति सिद्धम्। सम्यक्। तदेव ऊर्णापलशतं नाम परिमाणविशेषः एव, ऊर्णायाः परिमाणविशेषः एव, तच्च कम्बल्यम् इत्युच्यते। ऊर्णापलशतं नाम कम्बल्यम् इत्यर्थः। सम्यक्। एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अद्यतनपाठः अत्रैव उपसंह्रियते। अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भवामः। मुनित्रयं नमस्कृत्य लुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। एवञ्च तद्धितेषु छयद्विधिप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।